श्रीसूक्तम्। ॐ हिरण्यवर्णां हरिणीं सुवर्णरजतं रजां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो म आवह। ताम आवह जातवेदो लक्ष्मीम् अनपगामिनीं यस्यां हिरण्यं विन्देयं गामश्वं पुरुषान् अहम्। अश्वपूर्वां रथमध्यां हस्तिनाद प्रबोधिनीं श्रियं देवीम् उपहवये श्रीमादेवी जुषतां। कांसोस्मितां हिरण्यप्राकाराम् आर्द्रां ज्वलन्ती तृप्तां तर्पयन्तीं पद्मे स्थितां पद्मवर्णां तामिहोपहवये श्रियम्। चन्द्रां प्रभासां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टाम् उदारां तां पद्मिनीभिं शरणम् अहं प्रपद्ये अलक्ष्मीं मे नश्यतां त्वां ऋणे। आदित्यवर्णे तपसो विजातो वनस्पति तव वृक्षोत्थ बिल्वः तस्य फलानि तपसा नुदन्तु मायान्तरायाश्च बाह्या अलक्ष्मीः। उपेतु मां देवसखः कीर्तिं च मणिना सह प्रादुर्भूतोऽसुराष्ट्रेऽस्मिन् कीर्तिं वृद्धिं ददातु मे। क्षुत्पिपासामलां ज्येष्ठाम् अलक्ष्मीं नाशयाम्यहम् अभूतिम् असमृद्धिं च सर्वानिर्णोद मे गृहात्। गन्धद्वारां दुरादर्शां नित्यपुष्टां करीषिणीम् ईश्वरीं सर्वभूतानां तामिहोपहवये श्रियम्। मनसः काममाकुन्तीं वाचः सत्यम् अशीमहि पशूनां रूपन्यस्य मयि श्रीश्रयतां यशः। कर्दमेन प्रजा भूता मयि सम्भव कर्दम श्रियं वासय मे कूले मातरं पद्ममालिनीम्। आपःसृजन्तु सिग्धानि चिक्लितवस मे गृहे नीचदेवीं मातरं श्रियं वासय मे कुले। आर्द्रां पुष्करणीं पुष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो म आवह। आर्द्रां यः करणीं यष्टिं सुवर्णां हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो म आवह। ताम आवह जातवेदो लक्ष्मीम् अनपगामिनीं यस्यां हिरण्यं प्रभूतं गावो दासोऽश्वान् विन्देयं पुरुषान् अहम्। यश्चुचिप्रयतो भूत्वा जुयुयादाज्यमन्वहम्। सूक्तं पञ्चदशश्च श्रीकामः सततं जपेत् पद्मानने पद्म ऊरु पद्माक्षी पद्मसंभवे तन्मे भजसि पद्माक्षी येन सौख्यं लभाम्यहम्। अश्वदायै गोदायै धनदायै महाधने धनं मे लभतां देवी सर्वकामांश देहि मे। पद्मानने पद्मविपद्मपत्रे पद्मप्रिये पद्मदलायताक्षी विश्वप्रिये विष्णुमनोनुकूले त्वत्पादपद्मं मयि सन्निधस्त्वम्। पुत्रं पौत्रं धनं धान्यं हस्तश्वादिगवे रथं प्रजानां भवसि माता आयुष्मन्तं करोतु मे। धनम् अग्नि धनं वायु धनं सूर्यो धनं वसु धनम् इन्द्रो बृहस्पति वरुणं धनमस्तु मे। वैनतेय सोमं पीबतु वृत्रः सोमं धनस्य सोमिनो मह्यं ददातु सोमिनः। न क्रोधो न च मात्सर्यं न लोभो नाशुभा मतिः भवन्ति कृतपुण्यानां भक्तानां श्रीसूक्तं जपेत्। सरसीजनीलये सरोजहस्ते
धवलतरांशुकगन्धमाल्यशोभे भगवति हरिवल्लभे मनोज्ञे त्रिभुवनभूतिकरी प्रसीद मह्यम् विष्णुपत्नीं क्षमां देवीं माधवीं माधवप्रियां लक्ष्मीं प्रियसखीं देवीं नमामि अच्युतवल्लभाम् महालक्ष्मी च विद्महे विष्णुपत्नी च धीमहि तन्नो लक्ष्मीः प्रचोदयात् आनन्दः कर्दमः श्रीदः चिक्लीत इति विश्रुतः ऋषयः श्रियः पुत्राश्च श्रीदेवी देवता मता ऋणरोगादिदारिद्र्य पापक्षुत् अपमृत्यवः भवशोकमनस्तापा नश्यन्तु मम सर्वदा श्रीवर्चस्वम् आयुष्यम् आरोग्यम् अविदाशोभमानं महीयते धान्यं धनं पशुं बहुपुत्रलाभं शतसंवत्सरं दीर्घमायुः इति ऋग्वेदोक्तं श्रीसूक्तं सम्पूर्णम्। मुदा